నేతలు హరీష్ రావు, వెమ్ల ప్రశాంత్ రెడ్డి, సబితాంద్ర రెడ్డి ఎమ్మెల్యేలు, సుధీర్ రెడ్డి, కిషన్ రెడ్డి, జైపాల్ యాదవ్ తో పాటు పలువురు ప్రజాప్రతినిధులు పాల్గొన్నారు. 900 కోట్ల రూపాయల వ్యయంతో 21.36 ఎకరాల్లో G+14 అంతస్తుల్లో 1000 పడకల ఆసుపత్రిని నిర్మించనున్నారు. 300 ICU బెడ్స్, 16 ఆపరేషన్ థియేటర్లు ఉండేలా ఆసుపత్రి నిర్మాణం చేపట్టనున్నారు. ఈ మల్టీ సూపర్ స్పెషాలిటీ హాస్పిటల్ కు 900 కోట్లు కేటాయించారు. आत्मना दीपं दर्शयामि, वम अमृतात्मना अमृतोपहारान् निवेदयामि, समर्पयामि. देवमन्यङ्गनाधृतां घण्टालङ्करणार्थाय सङ्गणे स्वमयार्पिता कुङ्कुमं सर्वसौभाग्यसूचकं बालभूषणं स्वीकुरुष्व जगन्नाथ जपाकुसुमभासुरा. ते पराजने दोर्वा आरोहन्तु पुष्पिणीः, प्रदाश्च पुण्डरीकानितमुद्रस्य ग्रह इमे. ध्रुवन्ते राजा वरुणो, ध्रुवं देव बृहस्पतिः, ध्रुवन्त इन्द्रश्चाग्निश्चर प्रन्धारयतां ध्रुवम्. तस्मै देवा अधिप्रवन्न हयन्तो ब्रह्मणस्पतिः. यं वायुवात्मना ध्रुपवाग्रापयामि, रम्भण्यात्मना दीपं दर्शयामि, त्वमृतात्मना अमृतोपहारान् निवेदयामि. स्वसमेतु ते विश्वतः सोमवृष्णिजं भवावाजस्य सङ्गते. ॐ आप्याय स्वसमेतु ते विश्वतः सोमवृष्णियं भवावाजस्य सङ्गते. अलक्षणे राजा वरुणो, ध्रुवं देव बृहस्पतिः, ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयता ध्रुवम्. वलग्नं सुदिनं तदैव ताराबलं, चन्द्रबलं तदैव विद्याबलं, दैवबलं तदैव लक्ष्मीपते ते गृहगुं स्मरामि. ध्रुवं देव बृहस्पतिः, ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयता ध्रुवम्. प्रचरन्ति वानक्तं बलविच्छन्ति प्रयप्रच्छाः. पुष्ठवदिं ददातु या फलनेर्या अफला पुष्पायाश्च पुष्पिणेः, बृहस्पति प्रसूतास्तानो मञ्चन्त्वं हासः.
बृहस्पति प्रसोदास्तन मंचन हास ओम ममाग्ने वर्चो विहवेश्वस्तु वजन्द्वेन्धानास्तनुवम्बुषेम मह्यन्नमन्तां प्रतिशश्चतस्रस्त्वयाध्यक्षेण वृधनाजयेम मम देवा विहवे सन्दुदर्वजिन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमरुगोपमस्तु मह्यं वादपवतां कामे अस्मिन् मयि देवा द्रविडमायजन्तां मय्याशीरस्तु मयि देवहूतिः देव्या होतारा मनुषंत पूर्वेरिट्टा श्याम धनुवासुवीरा मह्यं यजन्तु मम यानि हव्याकोधि सत्या मनसो मे अस्तु येनो मानिकाङ्गतमच्चनाहं विश्वे देवासो अधिवोचता मे देवी शलुरवीरुणकृणात विश्वे देवास इह वीरयध्वं महास्महि प्रजया मातनोभिर्मारधामद्विषते सोमराजन् अग्निर्मण्यं प्रतिनदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वं प्रत्यञ्चोयन्तु निगतः पुनस्ते मयिषां चित्तं प्रबुधा विनेशतु धाता धातृणां भुवनस्य यस्पतिर्देवगो बृहस्पतेः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयत ध्रुवं ध्रुवं ध्रुवेण हविषा तस्मै देवा अतिब्रुवन् अयं च ब्रह्मणस्पतिः हिरण्यपात्रं मधो पूर्णं ददाति मदव्यासानेति एकदा ब्रह्मणमुपहरति एकदेव यजमान आयुस्तेजो ददाति यो वे पतये हर हर महादेव हर यो वेदादो स्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य यः परः स महेश्वरः कुरुष्वाङ्गिरसस्पते पूर्णानाम्ने शिलायै नमः शिलान्यासमुहूर्तस्सु मुहूर्तोऽस्त्वित्यनुगृह्णन्तु तोस्तु विचारपूजां समर्पयामि सनत् नगर चेस्ट् हास्पिटल्लो सीएम केसीआर भूमि पूज निर्वहिस्तुन्नारु लाइव चूसेद्दाम् मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः ममान्तरिक्षमुरुगोपमस्तु मह्यं वातः पवताङ्गामे अस्मिन् मयि देवा द्रविणमायजन्तां मयि आशीरस्तु मयि देवहूतिः देव्या होतारावनिजन्त पूर्वेरिष्टास्यामतनुवासुवीराः मह्यं यजन्तु मम यानि हव्याकोधिः सत्या मनसो मे अस्तु येनो मानिगाङ्गतमच्चनाहं विश्वे देवासो अधिवोचता मे देशरुर्वीरुर्णकृणोत विश्वे देवास इह वीरयध्वं महास्महि प्रजया मातनोभिर्मारवामद्विषते सोमराजन् अग्निर्मन्यं प्रतिनदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वं प्रत्यञ्चोयन्तु निगुतः पुनस्ते मयिषां चित्तं प्रबुधा विनेशत् धाता धातॄणां भुवनस्य यस्पतिर्देवगो सवितारमभिमातिशाहम्
इमं यज्ञमश्विनो वा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् पुरुव्यदानो महिषः शर्मयगोदलस्मिनः वे पुरोहूतः पुरुक्षो सनः प्रजायै हर्यश्वमृळयेन्द्रमानोरीरिषो मा परादाः येन सपत्ना पदे भवन्द्विन्द्राग्निभ्यामवबाधामहेतान् वसवो रुद्रादित्या उपरि स्पृशम् मोग्रम् चेत्तारमधिराजमक्रन् अर्वाञ्चमिन्द्रममुतो हवामहे योगोदिधनजिदश्वजित्या इमन्नो यज्ञम् विहवे जुषस्वास्य कुर्मो हरिवो मे दिनम् त्वा सुमङ्गलीरियम् मधुरिमागुम् समेतपश्यता सौभाग्यमशीलत्वायादासन्विपरेतना उपस्थे दे देविदिते किमन्नादमन्नाद्यायादधे आयङ्गोः पृष्टिरक्रमेत सनन्मातरम् पुनः पितरम् च प्रियम् सुवः त्रिगुंशत्तामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वाद्युभिः अस्य प्राणादपानत्यन्तश्च अतिरोचना व्यक्षन्महिषः सुवः षोडशैतानि नामानि यः पडे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते प्रार्थनापूर्वकनमस्कारान् समर्पयामि संमहित्वा उपस्थे देवे विदिते किमन्नादमन्नाद्यायादधे आयङ्गौः पृष्टिरक्रमेत सनन्मातरम् पुनः पितरम् च प्रयन् सुवः अमृतोपहारम् निवेदयामे संसर्वात्मने नमः ताम्बूलादि अखिलोपचारपूजार्थम् अक्षतान् समर्पयामि चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो ममावः राजा वरुणो ध्रुवम् देवो बृहस्पतिः ध्रुवम् इन्द्रश्चाग्निश्च राष्ट्रम् धारयताम् ध्रुवम् ध्रुवम् ध्रुवेण हविषा तस्मै देवाभिब्रुवन् अयम् च ब्रह्मणस्पति ध्रुवाद्योर्ध्रुवा पृथिवी ध्रुवम् विश्वमिदम् जगत् ध्रुवाः पर्वतायिमे ध्रुवो राजा विशावयौ इहैवैधिमा व्यधिष्ठाः पर्वत इला विचाचलिः इन्द्र इवेह ध्रुवस्तिष्ठा इह राष्ट्रमुदारय अभिधिष्ठवृतन्यतः अधरे सन्तु शत्रवः इन्द्र इव वृत्रहाधिष्ठा अवाः क्षेत्राणि सञ्जयन् इन्द्र एनमधीधरत् ध्रुवम् ध्रुवेण हविषा तस्मै देवाधिब्रुवन् अयम् च ब्रह्मणस्पति वर्णाम् हरिणीम् सुवर्णरजतस्रजा चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो भावः ताम् महावः जातवेदो लक्ष्मीमनपकामिणीम् यस्याम् हिरण्यम् विन्देयम् गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमद्याम् हस्तिनादप्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवी जुषताम् काम् सोऽस्मिताम् हिरण्यप्राक् आर्द्राञ्ज्वलन्तीम् तृप्ताम् दर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णान् दामिहो बह्वये श्रियम्
ओषधय संवदन्ते सोमेन सह राज्ञा यस्मै करोति ब्राह्मणस्तगो राजन् पालयामसि आप्यायस्वधमेतु ते विश्वतः सोमवृष्टियौ भवामाजस्य सङ्गते आप्याय स्वमरिन्दमसो मरिश्वाभिरोतिभिः भवानः सप्रतस्तमः छन्दे पयागुंसि समयन्तु वाजाः संवृष्ण्यान्यभिमातिशाः आप्यायमानो अमृताय सोमधिरिश्वभागस्युत्तमानिधिष्वा क्षेत्रस्य पतिनामयगोहितेनेव जयामसि कामश्वम्भोषयित्वा सनो वृणादीदृशे क्षेत्रस्य पते मधुमन्दमोर्मिन्धेणुरिव भयो अस्मासु धुङ्क्ष्वा मधुश्च्युतम् घृतमिव सुभूतमृतस्य नः पतयो मृळयन्तो ये भूताः प्रतरन्ति दिवानक्तम् बलिमिच्छन्तो विदुदस्य प्रेष्याः तेभ्यो बलिम् पुष्टिकामो हरामि मयि पुष्टिम् पुष्टिपतिर्ददातु या फलिनीर्या फला पुष्पायाश्च पुष्पिणी बृहस्पति प्रसूतास्तानो मुञ्चन्त्वगुंहसाः यावोषधयः सोमराज्ञे प्रविष्टा पृथिवी मनो तासान्त्वमस्युत्तमा प्रणो जीवाकवेषु वा अवदन्दीरवदन्दिव ओषधयः परि यञ्जीवमश्नवामहैन सरिष्याति पूरुषः याश्चेदमुपशृण्वन्ति याश्च दूरम् परागताः इह सङ्गत्यता सर्वा अस्मै सन्धत्तभेषजम् मा वोरिषत्खनिता यस्मै साहङ्खनामिव द्विपच्चतुष्पदस्माकगो सर्वमस्त्वनातुरम् ओषधयः संवदन्ते सोमेन साराज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि आशुश्रिशानो वृषभो न युद्मो घनाघनः शोभनश्च ऋषणीनाम् सङ्क्रन्दनो निमिष एकवीरश्यतगो सेनाजयत्साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जुष्णुना युत्कारेण दृश्यवनेन धृष्णुना तदिन्द्रेण जय ददत्साध्वन्युधो न रैजुहस्तेन वृष्णा सैजुहस्तैः सनिसङ्गिभिर्वशी सग्स्रष्टा युध इन्द्रो गणेन सगो सृष्टजित्सोमपाबाहुषद्योर्ध्वधन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहा मित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेद्य वितारथानाम् गोत्रविदम् गोविदम् वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगोस जाता अनुवीरयध्वमिन्द्रगोसखायो नु सगोरभद्रो बलविघ्नायस्थवीरः प्रवीरः सहस्वान् वादीतः बाणभुग्रः अभिवीरो अभिधत्वा सहोजादेत्रमिन्द्ररथमातिष्ठ गोविदो अभिगोत्राणि सहसागाहमानोधायो वीरशतमन्युरिन्द्रः दुश्यवनः प्रदनाशाणयुध्योऽस्माकगोसेनावतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुरयेतु सोमः देवसेनामपि भञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञादित्यानाम् मरुतागोषर्ध उग्रौ महामनसाम् भुवनस्य वानाम् घोषो देवानाम् जयतामुदस्ताद अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकय्यायिषवस्ताजयन्तो अस्माकम् वीरा उत्तरे भवन्त्वस्मानुदेवाताहवेषु उद्धरजयमघवन्नायुधान्युत्सत्तनाम् मामकानाम् महागुंसि उद्धृत्रान् भाजिनान्
तु घोषः उपप्रेतलयदानरस्थिरावस्सन्तु बाहवः इन्द्रो वश्यमयच्छत्वनाधृश्या यथा सता अवधृष्टा परापदशरव्ये ब्रह्मसघोषिता गच्छामित्रान् वैषमैषा कन्दनोच्छिषः मर्माणि ते वरमभिः स्थारयामि सोमस्त्व राजा मृतेनाभिवस्त